ఓం నమో నారాయణ. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని 70వ దశకం. ఇతి త్వయి రసాకులం రమితవల్లభే వల్లవాః కదాపి పురమంబికా కమితురంబికా కాననే సమేత్య భవతా సమం నిశి నిషేవ్య దివ్యోత్సవం సుఖం శుశుపురగ్రసిద్వ్రజపుముగ్రనాగస్తదా समुन्मुखमधोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरीं सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहनं त इह मां व्यधुर्वाहनं भवत्पदसमर्पणादमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययौ रजपदं च गोपामुदा तदापि खलु सीरणा विहरति त्वयि स्त्रीजनैः जहारधनदानुगः स किल शङ्खचूडो बलाः अतिद्रुतमनुद्रुतस्तमधमुक्तनारीजनं रोजितशिरोमणिं हलभृथे च तस्य ददाः वनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाममृतपारणादायिनं विचिन्त्य किमुनालपन् विरहतापिता गोपिका भोजराजभृतकस्त्वथ कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपनिष्ठुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोध जगदि धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिघूर्ण्यपशूनां छन्दसां निधिमवाप भवन्तं तुङ्गशृङ्गमुखमाश्वभियन्तं शंगृहय्यरभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्नमदयः सुरलोकं चित्रमद्य भगवन् वृषघातात् सुस्थिराजनीरुषस्थितिर्यूर्यां वर्धते च वृषचेतसि भूयोन्मोद इत्युभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्ष विभेदि इत्थमात्थः सितैः सह गोपैः गेहगस्त्वमववात पुरेश। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని సుదర్శనుడు అను గంధర్వునకు శాప విముక్తి, శంఖచూడ వృషభానుల సంహారము అను 70వ దశకం సమాప్తం. జై గోవింద, జై శ్రీకృష్ణ. ఓం నమో నారాయణ. జై శ్రీరామ్.